ओम सुखकल्याणपरको ओम कट्वायामि ब्रह्मणा ओम नमः सदा शास्त्रे यजमानो विद्धि हरितमा ओम अम्बे अम्बे गिरिबालिके नमामि यज्ञस्तना वसति स्वगः सुत्रिकाङ्गां लीलवासनिर्मा खड्गां चक्रगदेषु च पपरिगां शूलं कुसुण्डिं शिरा शङ्खां शङ्करदिं करिष्टिनयना सर्वं लघु सावधा नीला यस्य प्रेहशपातिर्जग्यमिमन्तनो त्वरिष्टं जज्ञगुं समिमन्दधातु विश्वे देवास इह मादयन्तावो प्रतिष्ठा ॐ हृदयाय नमः ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम् जह्वा इव प्रवयामुज्जिहानाः प्रभानवः शिश्रतेनाकमच्छ ॐ शीर्षे स्वाहा ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुं सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः ॐ शिखायै वौषट् ॐ मर्माणि ते पर्मणाच्छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु ॐ कवचाय हुम् ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात सम्बाहुभ्यां धमते सम्पत्त्रैर्द्याव भूमि जनयन् देव एकः ॐ नेत्रत्रयाय वौषट् ॐ मानस्तोके तनये मान आयुखिमानो गोकुमानो अश्वे खुरीरिकः मानो वीरानुद्रभामिनो बधीरेह विखमन्तः सदमितमाहवामहे ॐ अस्त्राय फट् ध्यानम् ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममर्गणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्रे त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्ष्णिहा ककुप्सोचिभिः शम्यन्तु त्वा द्विपदाजाश्च तुकपदा स्त्रिपदाजाश्च खड्पदाः विछन्दाजाश्च सच्छन्दाः सूचिभिः शम्यन्तु त्वा सह स्तोमाः सह छन्दस आवृतः सह प्रमारिकयः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्य धीरा अन्वारे वीरे रथ्यो न रश्मिन्न जजाग्रतो दूरमुदैति दैवन्तदु सुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिकां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीक्षिणो जदगे कृण्वन्ति विदधे खुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु जदप्रज्ञानमुत चेतो धृतिश्च जज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येन
येनेदं भूतं भुवनं भविष्यत्परिगृहीतमृतेन सर्वं येन जन्यस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजो गुखे यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तगुं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथे अश्वानेव जन्मनुख्याने नीयते भेषुभिर्वाजिन इव हृत्प्रतिष्ठन् जदचिरञ्जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात सभो